शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वक्रतुण्डा महाकाय कोटिसूर्यसमप्रभा अभिज्ञं कुरु मे देव सर्वकार्येषु सर्वदा अगजानन पद्मार्गं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे या कुन्दे ऋतुषारहारधवला या शुभ्रवस्त्रामृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्मासुतशङ्करा प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाव्यापः सद्गुरुज्ञानं श्रीब्रह्मानन्दपरमसुखदं केवलज्ञानमूर्तिं भावातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि अखण्डमण्डलाकारं व्याप्तं येन चराचरं कल्पनं दर्शितं येन तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। India is my country. India is my country. And all Indians are And all Indians are my brothers and sisters. my brothers and sisters. I love my